इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् केवलं 10 वर्षेषु एव स्टार्टअप इण्डिया मिशन इत्यभियानं क्रान्तिः अभवत्। प्रधानमन्त्रिणा तेषां यूनां प्रशंसा कृता ये नूतनानि स्वप्नानि द्रष्टुं साहसं प्रकटितवन्तः। विदेशमन्त्री डॉ एस जयशंकरः अवदत् यत् विगतदशकद्वयोः भारत-जापान-देशयोः सम्बन्धम् आर्थिकसम्बन्धात् व्यापकरूपेण सामरिकसहभागित्वेन च सफलतया परिवर्तितम्। भारत-जर्मनी-देशौ दूरसञ्चारसहकारविषये संयुक्तघोषणापत्रे हस्ताक्षराणि कृतवन्तौ। अमेरिकादेशेन ईरानदेशाय सावधानं कृतं यत् सः प्रदर्शकेषु हिंसककार्याचरणं निवारणाय सर्वविधोपायेषु विचारयन् अस्ति। अपि च बैडमिण्टन् क्रीडायां भारतीयः क्रीडकः लक्ष्यसेनः नवदिल्ल्याम् इण्डिया ओपन क्रीडायाः पुरुष एकलवर्गस्य प्रागुपान्त्यचक्रीय क्रीडायां चीनी ताइपे लिन चुन यी इत्यमुं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् केवलं 10 वर्षेषु एव स्टार्टअप इण्डिया मिशन इत्यभियानं क्रान्तिः अभवत्। अद्य नवदिल्ल्याः भारतमण्डपम् इत्यत्र राष्ट्रिय स्टार्टअप दिवसस्यावसरे स्टार्टअप इण्डिया इत्यस्य 10 वर्षाणां पूर्त्यवसरे कार्यक्रमं सम्बोधयता प्रधानमन्त्रिणा तेषां यूनां प्रशंसा कृता ये नूतनानि स्वप्नानि द्रष्टुं साहसं प्रकटितवन्तः। प्रधानमन्त्री अवदत् यत् राष्ट्रिय स्टार्टअप दिवसे स्टार्टअप संस्थापकानां नवान्वेषकाणां च एषा सभा नूतनस्य द्रुतगत्या विकासशीलस्य च भारतस्य भविष्यं प्रतिबिम्बयति। नेशनल स्टार्टअप डे का ये अवसर स्टार्टअप फाउंडर्स और इनोवेटर्स का ये समूह मैं अपने सामने नए और विकसित होते भारत का भविष्य देख रहा हूँ। अभी मुझे कुछ स्टार्टअप की दुनिया के लोगों से उनके कुछ अचीवमेंट्स थे, उनके जो प्रयोग थे उसे देखने का अवसर मिला। कुछ साथियों को सुनने का अवसर मिला। एग्रीकल्चर में काम कर रहे स्टार्टअप, फिनटेक, मोबिलिटी का सेक्टर, हेल्थ और सस्टेनेबिलिटी का फील्ड, आपके जो आइडियाज है वो सिर्फ मुझे नहीं हर किसी को इम्प्रेस करने वाला है। अवसरेऽस्मिन् श्रीमोदी एकस्मिन् कार्यक्रमे प्रदर्शनीक्षेत्रं गत्वा प्रदर्शकैः सह वार्तालापम् अकरोत्। नवान्वेषणं पोषणार्थम् उद्यमशीलता प्रोत्साहनाय निवेशचलितवृद्धिं समर्थनाय च परिवर्तनशील राष्ट्रिय कार्यक्रमरूपेण 16उत्तर-2000 वर्षे अस्मिन्नेव दिने प्रधानमन्त्रिणा नरेन्द्रमोदिना स्टार्टअप इण्डिया इत्यस्य आरम्भः कृतः आसीत्। उपक्रमस्य उद्देश्यम् अस्ति यत् भारतं कार्यान्वेषकाणां नैव अपितु कार्यनिर्मातॄणां देशं भवेदिति। विदेशमन्त्री डॉ एस जयशंकरः अवदत् यत् विगतदशकद्वयोः भारत-जापान-देशयोः सम्बन्धम् आर्थिकसम्बन्धात् व्यापकरूपेण सामरिकसहभागित्वेन च सफलतया परिवर्तितम्। डॉ जयशंकरः अद्य नवदेहलीनगरे जापानदेशस्य समकक्षीयेण तोशिमित्सु मोटेगी इत्यनेन सह वार्तालापस्य आरम्भे उक्तवान्। डॉ जयशंकरः अधोरेखितवान् यत् भारतस्य महासागर उपक्रमः भारत-प्रशान्तक्षेत्रयोः कृते दूरदृष्टिः जापानदेशस्य अनुरूपमेव अस्ति। Today, in our bilateral discussions, I hope to address with you key priorities in our ties, and some of which were already discussed when you called on the Prime Minister. But in addition, because you are coming here from the Philippines, that is illustrative of our Indo-Pacific convergence. You have also visited Qatar, Israel, and Palestine. So it shows our shared interest in that region, West Asia, Middle East, as you call it. It also underlines our energy commonality. So there is a lot that we have to discuss. केन्द्रीय गृहमन्त्री अमित शाहः अवदत् यत् मकर संक्रान्ति कृषकाणां पर्वः अस्ति। ते अस्मिन्नेव दिने नूतनवर्षस्य आरम्भं कुर्वन्ति। अद्य नवदिल्ल्यां 26,200 तृतीय अन्ताराष्ट्रिय वायुपट उत्सवम् अभिसम्बोधयन् श्री शाह अवदत् यत् कविना कालिदासेन
भारतस्य कृते उत्सवप्रियजनाः इति अतीव सुन्दरं वाक्यं प्रयुक्तम्, अर्थात् भारतस्य जनाः उत्सवप्रियाः सन्ति इति। सः अवदत् यत् प्रत्येकस्मिन् ऋतौ सर्वदा च देशस्य जनाः उत्सवानाम् आयोजनं कुर्वन्ति। श्रीशाहः अवदत् यत् उत्सवानां माध्यमेन समग्र समाजः एकत्रितः भवति तथा च समूहेन सह अग्रे गच्छति। उत्तरायणं तस्यैव परम्परायाः एकः भागः अस्ति। मूलतः ये किसानों का उत्सव है और यहाँ से किसान अपने नए साल की शुरुआत करते हैं। और कवि कालिदास ने भारत के लिए एक बहुत सुंदर शब्द प्रयोग किया था, उत्सव प्रिय जनाः। हर ऋतु में, हर सीजन में हमने उत्सवों का आयोजन किया है और उत्सव के माध्यम से पूरे समाज को एकत्रित कर हम आगे बढ़ने की सोच रखने वाले लोग हैं और उत्तरायण उसी का एक हिस्सा है। श्री शाह मकर संक्रांति, पोंगल, लोहड़ी, माघ बिहु, उत्तरायण संबद्ध पर्वाणाम् अवसरे देशस्य सर्वेभ्यः जनेभ्यः विशेषतः कृषकेभ्यः शुभाशयाः प्रेषितवान्। उपराज्यपालः विनय कुमार सक्सेना, मुख्यमंत्री रेखा गुप्ता च अस्मिन् कार्यक्रमे उपस्थितौ आस्ताम्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृहमन्त्रिणा अमित शाहेन राष्ट्रिय स्टार्टअप दिवसस्यावसरे सर्वेभ्यः शुभाशयाः प्रेषितम्। सामाजिकान्तर्जालीये पटले लिखिते सन्देशे श्रीशाहः अवदत् यत् अद्य राष्ट्रस्य स्टार्टअप वातावरणव्यवस्था वैश्विकमानचित्रे प्रकाशमानः अस्ति। सः अवदत् यत् अस्माकं युवकाः स्वस्य प्रतिभया, अध्यवसायेन, धैर्येण च राष्ट्रस्य स्टार्टअप कार्याणि प्रकाशितवन्तः। सः अवदत् यत् एतेषां स्टार्टअप इंडिया इत्यस्य 10 वर्षेषु युवकाः स्वप्नान् वास्तविकतायां परिवर्तितवन्तः। भारत जर्मनी देशौ दूरसञ्चार सहकार विषये संयुक्त आशय घोषणापत्रे हस्ताक्षराणि कृतवन्तौ। संचार मन्त्रालयेन सूचितं यत् उभौ पक्षौ नियमितरूपेण सूचनायाः उत्तमपद्धतीनां च आदानप्रदानस्य माध्यमेन उदयोन्मुखी तथा भविष्यकालिक प्रौद्योगिकीनां च सहयोगस्य प्रोत्साहनेन तथा नीति विनियामक संरचना विनिर्माण दूरसञ्चार ICT क्षेत्रेषु व्यापारस्य सुगमतायाः सौविध्यादीनां क्षेत्रेषु संयुक्त प्रयासानां माध्यमेन सहकारं वर्धयितुं सहमतौ अभवताम्। अस्मिन् मासे फेडरल रिपब्लिक ऑफ जर्मनी इत्यस्य फेडरल चांसलर फ्रेडरिक मर्ज इत्यस्य द्विदिवसीय भारतस्य आधिकारिक यात्रायाः समये घोषणापत्रेऽस्मिन् हस्ताक्षराणि जातानि। अमेरिका देशेन ईरान देशाय सावधानं कृतं यत् सः प्रदर्शकेषु हिंसककार्याचरणं निवारणाय सर्वविधोपायेषु विचारयन् अस्ति। गतरात्रौ न्यूयॉर्क नगरे संयुक्त राष्ट्रसंघस्य सुरक्षा परिषदः आपत्कालीन सत्रे अमेरिका देशस्य स्थायी प्रतिनिधिना मैक वॉल्ज इत्यनेन उक्तं यत् राष्ट्रपतिना ट्रम्पेन स्पष्टं कृतं यत् प्रदर्शकानां हत्यां निवारयितुं सर्वाणि विकल्पानि सन्ति। ईरान देशस्य उपस्थायी प्रतिनिधिः गुलाम हुसैन दारजी इत्येषः अवदत् यत् प्रत्यक्ष रूपेण वा कस्यापि आक्रमणस्य कार्याचरणस्य निर्णायकं विधिपूर्वकं च प्रतिकारं भविष्यति। प्रशासनं संसदः आगामि आयव्ययसत्रे वीज अधिनियमः 2026 आनेष्यति। नवदिल्ल्याम् अद्य कृषक कल्याण मन्त्री शिवराज सिंह चौहानः वार्ताहरान् सम्बोधयन् अवदत् यत् अस्य विधेयकस्य उद्देश्यं न्यूनगुणवत्तायुतानां कपटयुक्तानाम् अनधिकृतानां च बीजानि विक्रयण निवारणमस्ति। महिला प्रीमियर लीग क्रिकेट स्पर्धामालिकायां गुजरात जायंट्स दलं राजस्थान रॉयल चैलेंजर्स बेंगलुरु दलं सम्मुखीकरिष्यति। स्पर्धायाः आरम्भः सायं 7:30 भविष्यति। बैडमिंटन क्रीडायां भारतीयः क्रीडकः लक्ष्यसेनः नवदिल्ल्याम् इंडिया ओपन क्रीडायाः पुरुषेकलवर्गस्य प्रागुपान्त्यचक्रीय क्रीडायां चीनी ताइपे लिन चुन यी इत्यमुं सम्मुखीकरिष्यति इति वार्ताः।